चतुरधिकशततमः सर्गः। शृणु अथ चतुरधिकशततमः सर्गः। शृणु राजन्महासत्त्व यदर्थमहमागतः। पितामहेन देवेन प्रेषितोऽस्मि महाबल। तवाहं पूर्वके भावे पुत्रः परपुरञ्जय। माया संभावितो वीरो कालः सर्वसमाहरः। पितामहश्च भगवानाह लोकपतिः प्रभुः। समयस्ते कृतः सौम्य लोकान् सम्परिरक्षितुम्। संक्षिप्य हि पुरा लोकान् मायया स्वयमेव हि महार्णवेशयानोऽप्सु मां त्वं पूर्वमजीजनः। भोगवन्तं ततो नाग मनन्तमुदकेशयम् मायया जनयित्वा त्वं द्वौ च सत्त्वौ महाबलौ। मधुं च कैटभं चैव ययोरस्ति च यैर्वृता। इयं पर्वतसंबाधा मेदिनी चाभवत्तदा। पद्मे दिव्यैर्कसङ्काशे नाभ्यामुत्पाद्य मामपि प्राजापत्यं त्वया कर्म मयि सर्वं निवेशितम्। सोऽहं सन्न्यस्त भारो हि त्वामुपास्य जगत्पतिं। रक्षां विधत्स्व भूतेषु मम तेजस्करो भवान्। ततस्त्वमसि दुर्धर्षात् तस्मात् भावात् सनातनात्। रक्षां विधास्य भूतानां विष्णुत्वमुपजग्मिवान्। अदित्यां वीर्यवान् पुत्रो भ्रातॄणां वीर्यवर्धनः। समुत्पन्नेषु कृत्येषु तेषां साह्याय कल्पसे। स त्वमुज्जास्यमानासु प्रजासु जगतो वर। रावणस्य वधाकाङ्क्षी मानुषेषु मनो दधाः। दशवर्षसहस्राणि दशवर्षशतानि च कृत्वा वासस्य नियमं स्वयमेवात्मना पुरा। स त्वं मनोमयः पुत्रः पूर्णायुर्मानुषेष्विह। कालो नरवरश्रेष्ठ समीपमुपवर्तितुम्। यदि भूयो महाराज प्रजा इच्छस्युपासितुम्। बसवा वीरभद्रं ते एवमाह पितामहः। अथवा विजिगीषाते सुरलोकाय राघव। सनाथा विष्णुना देवा भवन्तु विगतज्वराः। श्रुत्वा पितामहेनोक्तं वाक्यं कालसमीरितं। राघवः प्रहसन् वाक्यं सर्वसंहारमब्रवीत्। श्रुत्वा मे देवदेवस्य वाक्यं परममद्भुतं। प्रीतिर्हि महती जाता तवागमनसम्भवा। त्रयाणामपि लोकानां कार्यार्थं मम सम्भवः। भद्रं तेस्तु गमिष्यामि यत एवाहमागतः। हृद्गतो यसि सम्प्राप्तो न मे तत्र विचारणा। मया हि सर्वकृत्येषु देवानां वशवर्तिनां। स्थातव्यं सर्वसंहार यथा याः पितामहः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे चतुरधिकशततमः सर्गः। अथ पञ्चाधिकशततमः सर्गः। तथा तयोः संवदतोर्दुर्वासा भगवान् ऋषिः। रामस्य दर्शनाकाङ्क्षी राजद्वारमुपागमत्। सोऽभिगम्य तु सौमित्री मुवाच ऋषिसत्तमः।
रामं दर्शय मे शीघ्रं पुरा मेऽर्थोऽति वर्तते। मुनेस्तु भाषितं श्रुत्वा लक्ष्मणः परवीरः अभिवाद्य महात्मानं वाक्यमेतदुवाचः। किं कार्यं ब्रूहि भगवन् को ह्यर्थः किं करोम्यहं व्यग्रो हि राघवो ब्रह्मन् मुहूर्तं परिपाल्यताम्। तच्छ्रुत्वा ऋषिशार्दूलः क्रोधेन कलुषीकृतः उवाच लक्ष्मणं वाक्यं निर्दहन्निव चक्षुषा। अस्मिन् क्षणे मां सौमित्रे रामाय प्रतिवेदय। अस्मिन् क्षणे मां सौमित्रे न निवेदयते यदि विषयं त्वां पुरं चैव शपिष्ये राघवं तथा। भरतं चैव सौमित्रे युष्माकं याच सन्ततिः नहि शक्ष्याम्यहं भूयो मन्युं धारयितुं हृदि। तच्छ्रुत्वा घोरसङ्काशं वाक्यं तस्य महात्मनः चिन्तयामास मनसा तस्य वाक्यस्य निश्चयम्। एकस्य मरणं मेस्तु मा भूत् सर्वविनाशनम् इति बुद्ध्या विनिश्चित्य राघवाय न्यवेदयत्। लक्ष्मणस्य वच श्रुत्वा रामः कालं विसृज्य च निश्रित्य त्वरितो राजा अत्रेः पुत्रं ददर्शः। सोऽभिवाद्य महात्मानं ज्वलन्तमिव तेजसा किं कार्यमिति काकुत्स्थः कृताञ्जलिरभाषत। तद्वाक्यं राघवेणोक्तं श्रुत्वा मुनिवरः प्रभु प्रत्याह रामं दुर्वासाः श्रूयतां धर्मवत्सल। अद्य वर्षसहस्रस्य समाप्तिर्मम राघव सोऽहं भोजनमिच्छामि यथा सिद्धं तवानघ। तच्छ्रुत्वा वचनं राजा राघवः प्रीतमानसः भोजनं मुनिमुख्याय यथा सिद्धमुपाहरत्। स तु भुक्त्वा मुनिश्रेष्ठ तदन्नममृतोपमम् साधु रामेति सम्भाष्य स्वमाश्रममुपागमत्। तस्मिन् गते मुनिवरे स्वाश्रमं लक्ष्मणाग्रजः संस्मृत्य कालवाक्यानि ततो दुःखमुपागमत्। दुःखेन च सुसन्तप्तः स्मृत्वा तद्घोरदर्शनम्। अवाङ्मुखो दीनमना व्याहर्तुं न शशाकः ततो बुद्ध्या विनिश्चित्य कालवाक्यानि राघवः। नैतदस्तीति निश्चित्य तूष्णीमासीन्महायशाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे पंचोत्तरशततमः सर्गः। अथ षडुत्तरशततमः सर्गः। अवाङ्मुखमथो दीनं दृष्ट्वा सोममिवाप्लुतं राघवं लक्ष्मणो वाक्यं हृष्टो मधुरमब्रवीत्। न सन्तापं महाबाहो मदर्थं कर्तुमर्हसि पूर्वनिर्माणबद्धा हि कालस्य गतिरीदृशी। जहि मां सौम्य विश्रब्धं प्रतिज्ञां परिपालय हीन प्रतिज्ञाः काकुत्स्थ प्रयान्ति नरकं नराः। यदि प्रीतिर्महाराज यद्यनुग्राह्यता मयि जहि मां निर्विशङ्कस्त्वं धर्मं वर्धय राघव। लक्ष्मणेन तथोक्तस्तु रामः प्रचलितेन्द्रियः मन्त्रिणः समुपानीय
तथैव च पुरोधसः अब्रवीच्च तदा वृत्तं तेषां मध्ये स राघव दुर्वासोऽभिगमं चैव प्रतिज्ञां तापसस्य च तच्छ्रुत्वा मन्त्रिणा सर्वे सोपाध्यायाः समासत वसिष्ठस्तु महातेजा वाक्यमेतदुवाचः दृष्टमेतन्महाबाहो क्षयन्ते रोमहर्षणम् लक्ष्मणेन वियोगश्च तव राम महायशः त्यजैनं बलवान् कालो मा प्रतिज्ञां वृथा कृताः प्रतिज्ञायां हि नष्टायां धर्मो हि विलयं व्रजेत् ततो धर्मे विनष्टेदु त्रैलोक्यं सचराचरं सदेवर्षिगणं सर्वं विनश्येत्तु न संशयः सत्वं पुरुषशार्दूल त्रैलोक्यस्याभिपालनात् लक्ष्मणेन विना चाद्य जगत्स्वस्थं कुरुष्वः तेषां तत्समवेतानां वाक्यं धर्मार्थसंहितं श्रुत्वा परिषदो मध्ये रामो लक्ष्मणमब्रवीत् विसर्जये त्वां सौमित्रे मा भूद्धर्म विपर्ययः त्यागो बधो वा विहितः साधूनां युवयं समम् रामेण भाषिते वाक्ये बाष्पव्याकुलितेन्द्रियः लक्ष्मणस्त्वरितः प्रायात् स्वगृहं न विवेशः स गत्वा सरयूतीरमुपस्पृश्य कृताञ्जलिः निगृह्य सर्वश्रोतांसि निश्वासं न मुमोचः अनिश्वसन्तं युक्तं तं सशक्राः साप्सरोगणाः देवाः सर्षिगणाः सर्वे पुष्पैरभ्यकिरंस्तदा अदृश्यं सर्वमनुजैः सशरीरं महाबलं प्रगृह्य लक्ष्मणं शक्र स्त्रिदिवं संविवेशः ततो विष्णोश्चतुर्भाग मागतं सुरसत्तमाः हृष्टाः प्रमुदिताः सर्वे पूजयन्ति स्म राघवम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे षडुत्तरशततमः सर्गः। अथ सप्तोत्तरशततमः सर्गः। विसृज्य लक्ष्मणं रामो दुःखशोकसमन्वितः पुरोधसो मन्त्रिणश्च नैगमांश्चेदमब्रवीत् अद्य राज्येऽभिषेक्ष्यामि भरतं धर्मवत्सलम् अयोध्यायाः पतिं वीरं ततो यास्याम्यहं वनम् प्रवेशयत संहारान् मा भूत्कालात्ययो यथा अद्यैवाहं गमिष्यामि लक्ष्मणेन गतां गतिम् तच्छ्रुत्वा राघवेणोक्तं सर्वाः प्रकृतयो भृशं मूर्धविः प्रणता भूमौ गतसत्त्वा इवाभवन् भरतश्च विसंज्ञोऽभूत् श्रुत्वा राघव भाषितं राज्यं विगर्हयामास वचनं चेदमब्रवीत् सत्येनाहं शपे राजन् स्वर्गभोगेन चैव हि न कामये यथा राज्यं त्वां विना रघुनन्दन इमौ कुशीलवौ राजन् न विशिच्य नराधिप कौशलेषु कुशं वीर मुत्तरेषु तथा लभम् शत्रुघ्नस्य च गच्छन्तु दूतास्त्वरित विक्रमाः इदं गमनमस्माकं शीघ्रमाख्यातुमाचिरम्
तच्छ्रुत्वा भरतेनोक्तम् दृष्ट्वा चापि यदोमुखान् पौरान् दुःखेन सन्तप्तान् वसिष्ठो वाक्यमब्रवीत्। वत्स राम इमाः पश्य धरणीम् प्रकृतिर्गताः ज्ञात्वैषामीप्सितम् कार्यम् मा चैषाम् विप्रियम् कृताः। वसिष्ठस्य तु वाक्येन उत्थाप्य प्रकृतिजनम् किं करोमीति काकुत्स्थः सर्वान् वचनमब्रवीत्। ततः सर्वाः प्रकृतयो रामं वचनमब्रुवन् गच्छन्तमनुगच्छामो यत्र राम गमिष्यसि। पौरेषु यदि ते प्रीतिर् यदि स्नेहो ह्यनुत्तमः सपुत्रदाराः काकुत्स्थो समं गच्छाम सत्पथम्। तपोवनं वा दुर्गं वा नदीमम्भो निधिं तथा वयं ते यदि न त्याज्याः सर्वान्नो नय ईश्वर। एषा न परमा प्रीति रेषनः परमो वरः हृद्गता नः सदा प्रीति स्तवानुगमने नृप। पौराणां दृढभक्तिं च बाढमित्येव सोऽब्रवीत् स्वकृतान्तं चान्ववेक्ष्य तस्मिन्नः निराघवः। कौशलेषु कुशं वीर मुत्तरेषु तथा लवम् अभिषिच्य महात्माना बुभौ रामः कुशीलभौ। अभिषिक्तौ सुतावङ्गे प्रतिष्ठाप्य पुरे ततः परिष्वज्य महाबाहुर्मूर्ध्न्युपाघ्राय चासकृत्। रथानां तु सहस्राणि नागानामयुतानि च दशचाश्वसहस्राणि एकैकस्य धनं ददौ। बहुरत्नौ बहुधनौ हृष्टपुष्टजनाश्रयौ स्वे पुरे प्रेषयामास भ्रातरौ तौ कुशीलभौ। अभिषिच्य ततो वीरौ प्रस्थाप्य स्वपुरे तदा दूतान् सम्प्रेषयामास शत्रुघ्नाय महात्मने। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे सप्तोत्तरशततमः सर्गः। अथ अष्टोत्तरशततमः सर्गः। ते दूता रामवाक्येन चोदिता लघुविक्रमाः प्रजग्मुर्मधुरां शीघ्रं चक्रुर्वासं न चाध्वनि। ततस्त्रिभिरहोरात्रैः सम्प्राप्य मधुरामद शत्रुघ्नाय यथा तत्त्व मा चख्युः सर्व एव तत्। लक्ष्मणस्य परित्यागं प्रतिज्ञां राघवस्य च पुत्रयोरभिषेकं च पौरानुगमनं तथा। कुशस्य नगरी रम्या विन्ध्यपर्वतरोदसी कुशावतीति नाम्ना सा कृता रामेण धीमता। श्रावस्तीति पुरी रम्या श्राविता च लवस्यः अयोध्यां विजनां कृत्वा राघवो भरतस्तथा। स्वर्गस्य गमनोद्योगं कृतवन्तौ महारथौ एवं सर्वं निवेद्याशु शत्रुघ्नाय महात्मने। गिरेमुस्ते ततो दूता स्त्वरराजेति चाब्रुवन् तच्छ्रुत्वा घोरशङ्काशं कुलक्षयमुपस्थितम्। प्रकृतिस्तु समानीय काञ्चनं च पुरोधतं तेषां सर्वं यथावृत्तमब्रवीद् रघुनन्दनः। आत्मनश्च विपर्यासं
भविष्यं भ्रातृभिः सह। ततः पुत्रद्वयं वीरः सोऽभ्यषिञ्चन्नराधिपः। सुबाहुर्मधुरां लेभे शत्रुघाती च वैदिशम्। द्विधा कृत्वा तु तां सेनां माधुरीं पुत्रयोर्द्वयोः। धनं च युक्तं कृत्वा वै स्थापयामास पार्थिवः। सुबाहुं मधुरायां च वैदिशे शत्रुघातिनं। ययौ स्थाप्य तदायोध्यां रथेनैकेन राघवः। सददर्श महात्मानं ज्वलन्तमिव पावकं। सूक्ष्मक्षौमाम्बरधरं मुनिभिः सार्धमक्षयैः। सोऽभिवाद्य ततो रामं प्राञ्जलिः प्रयतेन्द्रियः। उवाच वाक्यं धर्मज्ञं धर्ममेवानुचिन्तयन्। कृताभिषेकं सुतयोर्द्वयो राघवनन्दन। तवानुगमने राजन् विद्धि मां कृतनिश्चयम्। न चान्यदद्य वक्तव्य मतो वीर न शासनम्। विहन्यमानमिच्छामि मद्विधेन विशेषतः। तस्य तां बुद्धिमक्लीवां विज्ञाय रघुनन्दनः। बाढमित्येव शत्रुघ्नं रामो वाक्यमुवाचः। तस्य वाक्यस्य वाक्यान्ते वानराः कामरूपिणः। ऋक्षराक्षससङ्घाश्च समापेतुरनेकशः। सुग्रीवं ते पुरस्कृत्य सर्व एव समागताः। तं रामं द्रष्टुमनसः स्वर्गायाभिमुखं स्थितम्। देवपुत्रा ऋषिसुता गन्धर्वाणां सुतास्तथा। रामक्षयं विदित्वा ते सर्व एव समागताः। ते राममभिवाद्योचुः सर्वे वानरराक्षसाः। तवानुगमने राजन् सम्प्राप्ताः स्म समागताः। यदि राम विनास्माभिर्गच्छेस्त्वं पुरुषोत्तम। यमदण्डमिवोद्यम्य त्वयास्माभिनिपातिताः। एतस्मिन्नन्तरे रामं सुग्रीवोऽपि महाबलः। प्रणम्य विधिवद् वीरं विज्ञापयितुमुद्यतः। अभिषिच्याङ्गदं वीर मागतोऽस्मि नरेश्वर। तवानुगमने राजन् विद्धि मां कृतनिश्चयम्। तस्य तद्वचनं श्रुत्वा रामो रमयताम्बरः। वानरेन्द्रमतो वाचं मैत्रं तस्यानुचिन्तयन्। सखे शृणुष्व सुग्रीव न त्वयाहं विना कृतः। गच्छेयं देवलोकं वा परमं वा पदं महत्। तैरेव मुक्तः काकुत्स्थो बाढमित्यब्रवीत् स्मयन्। विभीषणमथोवाच राक्षसेन्द्रं महायशाः। यावत् प्रजा धरिष्यन्ति तावत् त्वं वै विभीषण। राक्षसेन्द्र महावीर्य लङ्कास्थः स्वं धरिष्यसि। यावच्चन्द्रश्च सूर्यश्च यावत् तिष्ठति मेदिनी। यावच्च मत्कथा लोके तावद् राज्यं तवास्त्विह। शासितश्च सखित्वेन कार्यन्ते मम शासनं। प्रजाः संरक्ष धर्मेण नोत्तरं वक्तुमर्हसि। किञ्चान्यद् वक्तुमिच्छामि राक्षसेन्द्र महाबल। आराधय जगन्नाथ मिक्ष्वाकुकुलदैवतम्। आराधनीयमनिशं
देवैरपि सवासवैः तथेति प्रतिजग्राह रामवाक्यं विभीषणः। राजा राक्षसमुख्यानां राघवाज्ञामनुस्मरन् तमेव मुक्त्वा काकुत्स्थो हनुमन्तमथाब्रवीत् जीविते कृतबुद्धिस्त्वं मा प्रतिज्ञां वृथा कृताः। मत्कथाः प्रचरिष्यन्ति यावल्लोके हरीश्वर तावद् रमस्व सुप्रीतो मद्वाक्यमनुपालयन्। एवमुक्तस्तु हनुमान् राघवेण महात्मना वाक्यं विज्ञापयामास परं हर्षमवाप च। यावत्तव कथा लोके विचरिष्यति पावनी तावत् स्थास्यामि मेदिन्यां तवाज्ञामनुपालयन्। जाम्बवन्तं तथोक्त्वा तु वृद्धं ब्रह्मसुतं तदा मैन्दं च द्विविधं चैव पञ्चजाम्बवता सह। यावत् कलिश्च सम्प्राप्तस्तावज्जीवत सर्वदा। तदेव मुक्त्वा काकुत्स्थः सर्वांस्तान् ऋक्षवानरान् उवाच बाढं गच्छध्वं मया सार्धं यथोदितम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे अष्टोत्तरशततमः सर्गः। अथ नवाधिकशततमः सर्गः। प्रभातायां तु शर्वर्यां पृथुवक्षा महायशाः रामः कमलपत्राक्षः पुरोधसमथाब्रवीत्। अग्निहोत्रं व्रजत्वग्रे दीप्यमानं सहद्विजैः वाजपेयातपत्रं च शोभमानं महापथे। ततो वसिष्ठस्तेजस्वी सर्वं निरवशेषतः चकार विधिवद्धर्मं महाप्रास्थानिकं विधिम्। ततः सूक्ष्माम्बरधरो ब्रह्ममावर्तयन् परम् कुशान् गृहीत्वा पाणिभ्यां सरयूं प्रययावथ। अव्याहरन् क्वचित् किञ्चिन्निश्चेष्टो निःसुखः पथि निर्जगाम गृहात् तस्मात् दीप्यमानो यथांशुमान्। रामस्य दक्षिणे पार्श्वे पद्माश्रीः समुपाश्रिता सभ्येऽपि च मयि देवी व्यवसायस्तथाग्रतः। शरा नानाविधाश्चापि धनुरायत्तमुत्तमम् तथायुधश्च ते सर्वे ययुः पुरुषविग्रहाः। वेदा ब्राह्मणरूपेण गायत्री सर्वरक्षिणी ओङ्कारोऽथ वषट्कारः सर्वे राममनुव्रताः। ऋषयश्च महात्मानः सर्व एव महीसुराः अन्वगच्छन् महात्मानं स्वर्गद्वारमपावृतम्। तं यान्तमनुगच्छन्ति यन्तःपुरचराः स्त्रियः सवृद्धबालदासीकाः सवर्षवरकिङ्कराः। सान्तःपुरश्च भरतः शत्रुघ्नसहितो ययौ रामं गतिमुपागम्य साग्निहोत्रमनुव्रताः। ते च सर्वे महात्मानः साग्निहोत्राः समागताः सपुत्रदाराः काकुत्स्थ मनुजग्मुर्महामतिम्। मन्त्रिणो भृत्यवर्गाश्च सपुत्रपशुबान्धवाः सर्वे सानुगा राम मन्वगच्छन् प्रहृष्टवत्। ततः सर्वाः प्रकृतयो हृष्टपुष्टजनावृताः
गच्छन्तमनुगच्छन्ति राघवं गुणरञ्जिताः। ततः सस्त्री पुमांसस्ते सपक्षि पशुबान्धवाः राघवस्यानुगाः सर्वे हृष्टा विगतकल्मषाः। स्नाताः प्रमुदिताः सर्वे हृष्टपुष्टाश्च वानराः दृढं किल किला शब्दैः सर्वं राममनुव्रतम्। न तत्र कश्चिद्दीनो वा व्रीडितो वापि दुःखितः हृष्टं समुदितं सर्वं बभूव परमाद्भुतम्। द्रष्टुकामोऽथ निर्यान्तं रामं जानपदो जनः यः प्राप्तः सोऽपि दृष्ट्वैव स्वर्गायानुगतो जनः। ऋक्षवानररक्षांसि जनाश्च पुरवासिनः आगच्छन् परया भक्त्या पृष्ठतः सुसमाहिताः। यानि भूतानि नगरेऽप्यन्तर्धानगतानि च राघवं तान्यनुययुः स्वर्गाय समुपस्थितम्। यानि पश्यन्ति काकुत्स्थं स्थावराणि चराणि च सर्वाणि रामगमने अनुजग्मुर्हितान्यपि। नोच्छ्वसत्तदयोध्यायां सुसूक्ष्ममपि दृश्यते तिर्यज्ञो निगताश्चैव सर्वे राममनुव्रताः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 9+100तमः सर्गः। अथ 10+100तमः सर्गः। अध्यर्धयोजनं गत्वा नदीं पश्चान्मुखाश्रिताम् सरयूं पुण्यसलिलां ददर्श रघुनन्दनः। तां नदीमाकुलावर्तां सर्वत्रानुसरन् नृपः आगतः सप्रजो रामस्तं देशं रघुनन्दनः। अथ तस्मिन् मुहूर्ते तु ब्रह्मालोकपितामहः सर्वैः परिवृतो देवैर्भूषितैश्च महात्मभिः। आययौ यत्र काकुत्स्थः स्वर्गाय समुपस्थितः विमानशतकोटिभिर्दिव्याभिरभिसंवृतः। दिव्यतेजोवृतं व्योम ज्योतिर्भूतमनुत्तमम् स्वयं प्रभैः स्वतेजोभिः स्वर्गिभिः पुण्यकर्मभिः। पुण्यावाता बभुश्चैव गन्धवन्तः सुखप्रदाः पपात पुष्पवृष्टिश्च देवैर्मुक्ता महौघवत्। तस्मिन् स्तूर्यशतैः कीर्णे गन्धर्वाप्सरसङ्कुले सरयूसलिलं रामः पद्भ्यां समुपचक्रमे। ततः पितामहो वाणीं त्वन्तरिक्षादभाषत आगच्छ विष्णो भद्रं ते दिष्ट्या प्राप्तोऽसि राघव। भ्रातृभिः सह देवाभै प्रविशस्व स्विकां तनुं यामिच्छसि महाबाहो तां तनुं प्रविशस्विकाम्। वैष्णवीं तां महातेजो यद्वाकाशं सनातनं त्वं हि लोकगतिर्देव न त्वां केचित् प्रजानते। ऋते मायां विशालाक्षीं तव पूर्वपरिग्रहां त्वामचिन्त्यं महद्भूतमक्षयं चाजरं तथा। यामिच्छसि महातेजस्तां तनुं प्रविशस्वयम्। पितामहवच श्रुत्वा विनिश्चित्य महामतिः
विवेश वैष्णवं तेजः सशरीरः सहानुजः ततो विष्णुमयं देवं पूजयन्ति स्म देवताः साध्या मरुद्गणाश्चैव सेन्द्राः साग्निपुरोगमाः ये च दिव्या ऋषिगणा गन्धर्वाप्सरसश्चयाः सुपर्णनागयक्षाश्च दैत्यदानवराक्षसाः सर्वं पुष्टं प्रमुदितं सुसम्पूर्णमनोरथं साधु साध्वितितैर्देवैस्त्रिदिवं गतकल्मषम् अथ विष्णुर्महातेजः पितामहमुवाच येषां लोकं जनौघानां दातुमर्हसि सुब्रत इमे हि सर्वे स्नेहान्मा मनुयाता यशस्विनः भक्ता हि भजितव्याश्च त्यक्तात्मानश्च मत्कृते तच्छ्रुत्वा विष्णुवचनं ब्रह्मा लोकगुरुः प्रभुः लोकान् सन्तानकान् नाम यास्यन्ति मे समागताः यच्च तिर्यग्गतं किञ्चित् त्वामेव मनुचिन्तयत् प्राणांस्त्यक्षति भक्त्या तत् सन्तानेषु निवत्स्यति सर्वैर्ब्रह्मगुणैर्युक्ते ब्रह्मलोकादनन्तरे वानराश्च स्विकां योनि मृक्षाश्चैव तथा ययुः येभ्यो विनिश्रिताः सर्वे सुरेभ्यः सुरसम्भवाः तेषु प्रविविशे चैव सुग्रीवः सूर्यमण्डलम् पश्यतां सर्वदेवानां स्वान् पितॄन् प्रतिपेदिरे तथा ब्रुवति देवेशे गोप्रतारमुपागताः भेजिरे सरयूं सर्वे हर्षपूर्णाश्रुविक्लवाः अवगाह्याप्सुयो यो वै प्राणांस्त्यक्त्वा प्रहृष्टवत् मानुषं देहमुत्सृज्य विमानं सोऽध्यरोहत तिर्यग्योनिगतानां च शतानि सरयूजलम् सम्प्राप्य त्रिदिवं जग्मो प्रभासुरवपुईशितो दिव्यादिव्येन वपुषा देवादीप्ता इवाभवन् गत्वा तु सरयूतोऽयं स्थावराणि चराणि च प्राप्य तत्तोयविक्लेदं देवलोकमुपागमन् तस्मिन् येऽपि समापन्ना ऋक्षवानरराक्षसाः तेऽपि स्वर्गं प्रविविशुर् देहान् निक्षिप्य चाम्भसि ततः समागतान् सर्वान् स्थाप्य लोकगुरुर्दिवि हृष्टैः प्रमुदितैर्देवैर्जगाम त्रिदिवं महत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 10+100तमः सर्गः। अथ 11+100तमः सर्गः। एतावदेतदाख्यानं सोत्तरं ब्रह्मपूजितं रामायणमिति ख्यातं मुख्यं वाल्मीकिना कृतं। ततः प्रतिष्ठितो विष्णुः स्वर्गलोके यथा पुरा तेन व्याप्तमिदं सर्वं त्रैलोक्यं सचराचरम्। ततो देवाः सगन्धर्वाः सिद्धाश्च परमर्षयः नित्यं शृण्वन्ति संहृष्टा काव्यं रामायणं दिवि। इदमाख्यानमायुष्यं सौभाग्यं पापनाशनं रामायणं वेदसमं
श्राद्धेषु श्रावयेद्बुधः अपुत्रो लभते पुत्र मदनो लभते धनम् सर्वपापैः प्रमुच्येत पादमप्यस्य यः पठेत् पापान्यपि च यः कुर्यात् दहन्यः निमानवः पठत्येकमपि श्लोकम् पापात् स परिमुच्यते वाचकाय च दातव्यम् वस्त्रम् धेनुहिरण्यकम् वाचके परितुष्टे तु तुष्टाः स्युः सर्वदेवताः एतदाख्यानमायुष्यम् पठन् रामायणम् नरः सपुत्रपौत्रो लोकेऽस्मिन् प्रेत्य चेह महीयते रामायणम् गोविसर्गे मध्याह्ने वा समाहितः सायाह्ने वा पराह्णे च वाचयन्नावसीदते अयोध्यापि पुरी रम्या शून्या वर्षगणान् बहून् ऋषभम् प्राप्य राजानम् निवासमुपयास्यति एतदाख्यानमायुष्यम् स भविष्यम् सहोत्तरम् कृतवान् प्रचेतसः पुत्र तद्ब्रह्माप्यन्वमन्यत अश्वमेधसहस्रस्य वाजपेयायुतस्य च लभते श्रवणादेव सर्गस्यैकस्य मानवः प्रयागादीनि तीर्थानि गंगाद्याः सरितस्तथा नैमिषादीन्यरण्यानि कुरुक्षेत्रादिकान्यपि गतानि तेन लोकेऽस्मिन् येन रामायणम् श्रुतम् हेमभारम् कुरुक्षेत्रे ग्रस्ते भानौ प्रयच्छति यश्च रामायणम् लोके शृणोति सदृशा बुभौ सम्यक् श्रद्धा समायुक्तः शृणुते राघवीम् कथाम् सर्वपापात् प्रमुच्येत विष्णुलोकम् स गच्छति आदिकाव्यमिदम् त्वार्षम् पुरा वाल्मीकिना कृतम् यः शृणोति सदा भक्त्या स गच्छेद् वैष्णवीम् तनुम् पुत्रदाराश्च वर्धन्ते सम्पदः सन्ततिस्तथा सत्यमेतद्विदित्वा तु श्रोतव्यम् नियतात्मभिः गायत्र्याश्च स्वरूपम् तद् रामायणमनुत्तमम् अपुत्रो लभते पुत्र मदनो लभते धनम् सर्वपापैः प्रमुच्येत पदमप्यस्य यः पठेत् यः पठेत् शृणुयान् नित्यम् चरितम् राघवस्य भक्त्या निष्कल्मषो भूत्वा दीर्घमायुरवाप्नुयात् चिन्तयेद् राघवम् नित्यम् श्रेयः प्राप्तुम् य इच्छति श्रावयेदिदमाख्यानम् ब्राह्मणेभ्यो दिने दिने यस्त्विदम् रघुनाथस्य चरितम् सकलम् पठेत् सोऽसुक्षये विष्णुलोकम् गच्छत्येव न संशयः पिता पितामहस्तस्य तथैव प्रपितामहः तत्पिता तत्पिता चैव विष्णुं यान्ति न संशयः चतुर्वर्गप्रदम् नित्यम् चरितम् राघवस्य तु तस्माद् यत्नवता नित्यम् श्रोतव्यम् परमम् सदा शृण्वन् रामायणम् भक्त्या यः पादम् पदमेव वा स याति ब्रह्मणः स्थानम् ब्रह्मणा पूज्यते सदा एवमेतत्पुरावृत्त माख्यानम् भद्रमस्तु वः प्रव्याहरत विश्रद्धम् बलम् विष्णोः प्रवर्धताम्।
इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 11शोत्तरशततमः सर्गः।